ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे स्मः। तद्धितप्रकरणे अपि अपत्याधिकारप्रकरणम् इति अस्माभिः पठ्यमानं वर्तते। अस्य प्रकरणस्य 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इति सूत्रस्थः विचारः कृतः। तत्र भ्रातुः अन्यस्मिन् सपिण्डे स्थविरतरे जीवति, पुत्रप्रभृतेः अपत्यं जीवदेव योसंज्ञं वा स्यात् इति तस्य सूत्रार्थः अस्माभिः दृष्टः। पुनः सूत्रार्थः कथं लब्धः इति तद्विषये मूले एव काश्चन स्पष्टताः कृताः ग्रन्थकारेण। तत्रोक्तम् एकं जीवति ग्रहणम् अपत्यस्य विशेषणं द्वितीयं सपिण्डस्य। पुनः स्थविरतरे इत्यत्र तरनिर्देशः तु उभयोः अपि उत्कर्षार्थः वर्तते इत्युक्तम्। उभयोः नाम कयोः तद् अग्रिमायां पङ्क्तौ स्पष्टीकृतं। स्थानेन वयसा च उत्कृष्टे पितृव्ये मातामहे भ्रातरिवा जीवति इति। ततः अस्माभिः उदाहरणं दृष्टं। गार्ग्यस्य अपत्यं गार्ग्यायणः गार्ग्यो वा इति। नाम युवापत्यापक्षे तत्र युवसंज्ञं निमित्तीकृत्य प्रत्ययः यः भवति सः प्रत्ययः गार्ग्यायणः इत्यत्र दृष्टः। यस्मिन् पक्षे युवसंज्ञा न भवति, गोत्रसंज्ञा एव भवति, तत्र तु गार्ग्यः इत्येव प्रयोगः भवति। तदनन्तरं प्रत्युदाहरणानि दृष्टानि। स्थविरतरे इति किं? स्थानवयोन्यूने तु गार्ग्यः एव भवति इति। पुनः जीवति इति कुतः? जीवति एकं शत्रन्तं वर्तते, अपि च द्वितीयं क्रियापदं किल वर्तते। तत् कुतः इति चेत् मृते मृतः वा गार्ग्यः एव इति तत्र प्रत्युदाहरणं दृष्टं। तदनन्तरम् अस्माभिः वार्तिकम् आरब्धम्। वार्तिकं भवति वृद्धस्य च पूजायाम् इति। तत्र अस्य वार्तिकस्य अस्माभिः आरम्भः कृतः, अपि च वार्तिकस्य अर्थः अपि अस्माभिः ज्ञातः। वार्तिकस्य अर्थज्ञानाय वार्तिकस्थानां पदानां तत्र विशिष्य एकस्य पदस्य अस्माकं कृते अर्थः उक्तः मूले एव। नाम गोत्रस्य एव वृद्धसंज्ञा प्राचां मते इति। नाम प्राचां तत्र वृद्ध इति नाम गोत्रस्य एव भवति। ततः अर्थः अपि उक्तः। गोत्रस्य युवसंज्ञा भवति कदा? पूजायां गम्यमानायाम् इत्युक्तम्। एवञ्च वार्तिकस्य च तत्र अर्थविचारः अस्माभिः कृतः गतपाठे 11 पाठे। इदानीम् अपत्याधिकारप्रकरणस्यास्य 12 पाठस्य आरम्भो भवति। अस्मिन् पाठे तदेव व्याख्यातारम् अग्रे अनुसरामः। व्याख्यायां किमुच्यते तद्रक्ष्यामः। व्याख्यानम् अनुसरन्तः मूलस्य अपि स्पष्टीकरणं कुर्मः। व्याख्यायाम् अन्तिमा पङ्क्तिः अस्माभिः इत्थं पठिता आसीत्। तथा च वार्तिकस्य फलितम् अर्थमाह गोत्रस्य युवसंज्ञां पूजायां गम्यमानायाम् इति। इतः अग्रे कथयति उदाहरति। नाम
उदाहरणं प्रस्तौति। किं कथयति? तत्र भवान् गार्ग्यायणः इति। कथयति नाम इदमेव उदाहरणं वर्तते। किं? तत्र भवान् गार्ग्यायणः इति कथयति अग्रे। तत्र भवान् इति पूज्यवाची। एवं खलु? युवसंज्ञकानाम् अल्पवयस्कत्वेन तत्र वृद्ध अधीनत्वेन सुखितया च पूजा इति। एवं किल? उदाहरणे तत्र भवान् गार्ग्यायणः इति वार्तिकस्य इदम् उदाहरणम् अस्माभिः पठ्यमानं वर्तते। तत्र भवान् इति यद् प्रयुक्तं वर्तते किल, तद् पूज्यवाचकत्वं भजते। पूज्यवाची अयं शब्दः अथवा इदं पदं पूज्यवाची वर्तते। किं? तत्र भवान् इति। अस्मिन् सन्दर्भे अपि अस्माभिः अग्रे पठिष्यते, आगमिष्यति। तत्र भवान् इति तत्र समस्तपदमिव दृश्यते। कुतः पूज्यवाचकत्वं, कः तत्र नियमः इत्यादि सर्वं पठिष्यते। भवतु। परन्तु उदाहरणे नाम गार्ग्यायणः यः वर्तते सः प्रकृते पूज्यः वर्तते इति कृत्वा तत्स्फोरणाय अत्र तत्र भवान् इति विशेषणं प्रयुक्तं वर्तते। अग्रे कथयति युवसंज्ञकानाम् अल्पवयस्कत्वेन वृद्धाधीनत्वेन सुखितया च पूजा इति। नाम युवसंज्ञकाः ये भवन्ति तेषां निश्चयेन अल्पं वयः भवति। केषामपेक्षया? वृद्धानाम् अपेक्षया। युवा च कः तदस्माभिः ज्ञातं त्रिभिः सूत्रैः। अपत्यं पौत्रप्रभृति गोत्रम् इति तु गोत्रसंज्ञाविधायकं, परन्तु जीवतिद्वंशे युवा इति अग्रे युवसंज्ञाविधायकं। भ्रातरि च जायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इति सूत्रत्रयेण तत्र युवसंज्ञाविषये अस्माभिः दृष्टम्। इदानीं वार्तिकेन उच्यमानं वर्तते। गोत्रस्य एव वृद्धसंज्ञा, गोत्रसंज्ञकस्य युवसंज्ञा भवति यदि पूज्या तत्र पूजा गम्यमाना अस्ति तर्हि पूजा कथं गम्यमाना भवति तस्मिन् विषये व्याख्यात्र उच्यमानं वर्तते। सः विषयः अस्माभिः अत्र द्रष्टव्यः। कथयति युवसंज्ञकानाम् अल्पवयस्कत्वेन वृद्धाधीनत्वेन सुखितया च पूजा इति। नाम ते अल्पवयस्काः स्युर्नाम के येषां युवसंज्ञा भवति। एवं किल? प्रकृते वार्तिकेन कस्य युवसंज्ञा उच्यमाना वर्तते? गोत्रसंज्ञकस्य युवसंज्ञा उच्यमाना वर्तते। एवं किल? कदा? सम्माने गम्यमाने। सम्माननं कथं? नाम तेषां वृद्धाधीनत्वमेव सम्माननं। नाम एषः गोत्रसंज्ञकः यस्य युवसंज्ञा अधुना विधीयमाना वर्तते सः तावान् उत्तमः वर्तते यत् आत्मानं वृद्धानाम् अधीनत्वेन एव स्थापयति। यथा वृद्धाः वदन्ति तथा करोति। वृद्धान् पृष्ट्वा करोति। वृद्धैः ये हितकराः नियमाः तस्य जीवनस्य कृते कृताः वर्तन्ते तेषां नियमानां पालनं करोति। कदापि वृद्धवचनं विरुद्ध्य न कथयति। अतः एतादृशः उत्तमः एषः गोत्रसंज्ञकः सः पूज्यः वस्तुतः। यतः वृद्धानां वचनं श्रुत्वा तदनुसारं स्वकीयानाम् इन्द्रियाणाम् उपरि नियन्त्रणं विधाय तत्र स्वकीयं जीवनम् अग्रे नेतव्यम् इत्यपि एकस्य संयमस्य विषयः भवति।
अतः तादृशः एषः संयमी गोत्रसंज्ञकः सः पूज्यः वर्तते इति अभिप्रायः वर्तते व्याख्यातुः अस्याः पङ्क्तेः। वृद्धाधीनत्वेन सुखितया च पूजा, नाम सुखेन तस्य पूजा गम्यमाना भवति। कुतः? यतः सः एवं रीत्या आचारवान् वर्तते। अतः तस्मिन् पूजायां गम्यमानायां तस्मिन् गोत्रसंज्ञके तस्य युवसंज्ञा भवति इति अग्रे कथयति। तां गोत्रप्रभृतिः तृतीयोऽपि मन्यते इति। तां पूजाम् इत्यर्थः। एवं किल गोत्रप्रभृति तृतीयः यः वर्तते सः अपि मन्यते, नाम तदेव तादृशपूजाभावः, तादृशसत्कारस्य भावः गोत्रसंज्ञकः यः वर्तते सोऽपि मन्यते, नाम तस्मिन् अपि सः भवति, यस्य अस्माभिः युवसंज्ञा अत्र उच्यमाना वर्तते इति। नाम तदेव वृद्धानां कथने आत्मनः व्यापारः, वृद्धानां कथने स्वकीयं जीवनम् इत्यादि आचारविषयं सः तृतीयः जनः यः गोत्रसंज्ञकः वर्तते, नाम पिता पुत्रः पौत्रश्च। पौत्रादेः खलु अस्माभिः गोत्रसंज्ञा विहिता, अतः सोऽपि तत् अङ्गीकरोति, एवं खलु। अतः तत्र तस्य इदमेव वस्तुतः पूजात्वं गम्यते, अतः युवसंज्ञा तस्य सम्पद्यते। तदेव अग्रे कथयति। अत्र युवसंज्ञा विधिसामर्थ्यात् स्वार्थे युवप्रत्ययो बोध्यः इति। नाम प्रकृते स्वार्थे अयं प्रत्ययः वर्तते। एतेन यत् सूत्रत्रयेण अस्माभिः पूर्वं युवसंज्ञा पठिता, सा युवसंज्ञा भवति इति तु नास्ति, एवं किल। सा युवसंज्ञा अस्य भवति इति नास्ति, परन्तु पूजायां गम्यमानायां गोत्रसंज्ञकस्य यः अर्थः स एव प्रकृते अस्य युवसंज्ञकस्यापि भविष्यति। कुतः? यथा गोत्रसंज्ञकस्य युवसंज्ञा खलु एषा विहिता। आम्, पूजार्थः तत्र अतिरिक्तः गम्यमानः वर्तते, परन्तु एतं गोत्रं वयं यथा अस्माभिः पूर्वं तत्र युवसंज्ञायाः प्रकारत्रयं पठितं, तादृशः अर्थः अत्र अस्य तत्र गोत्रसंज्ञकस्य तु न भवति। गोत्रसंज्ञकः एव गृह्यते, परन्तु तस्य युवसंज्ञा कुतः? युवसंज्ञा पूजायां गम्यमानायां तावदेव। नाम युवसंज्ञयापि अत्र युवसंज्ञकेन प्रत्ययेन अपि अत्र गोत्रसंज्ञकस्य एव बोधः भवति इति अभिप्रायः वर्तते पङ्क्तेः। एवं किल इति वार्तिकस्य उदाहरणम्। अग्रे कथयति प्रत्युदाहरणं मूले कथयति, यत्तु व्याख्यात्रा न चर्चितम्, अस्माभिः चर्चयिष्यते। कथयति पूजा इति किं गार्ग्यः इति। नाम पूजायां गम्यमानायां तत्र युवसंज्ञा सम्पद्यते। पूजार्थः यदि गम्यमानः नास्ति तर्हि तु युवसंज्ञा न भवति, अपि तु गोत्रसंज्ञा एव भवति, एवं किल। एवञ्च गत उदाहरणे अस्माभिः तत्र गोत्रप्रत्ययान्तात् युवप्रत्ययः कृतः इत्यपि स्मर्तव्यम्, एवं खलु। गर्गस्य गोत्रापत्यं गार्ग्यः, तस्यैव युवसंज्ञा विहिता इति कृत्वा युवसंज्ञां निमित्तीकृत्य तत्र प्रत्ययः अपि अस्माभिः विहितः। कः प्रत्ययः? फक् प्रत्ययः विहितः।
ञञोश्च इत्यनेन एवं खलु। तर्हि अस्तु, इदानीं प्रत्युदाहरणं पश्यामः। प्रत्युदाहरणं किं कथयति? नाम गार्ग्यः गार्ग्यः इत्यत्र तु नाम पूजार्थः गम्यमानः नास्ति। पूजार्थः गम्यमानः नास्ति इति कृत्वा तत्र युवसंज्ञा अपि न भवति। युवसंज्ञा यदि न भवति तर्हि युवसंज्ञां निमित्तीकृत्य तत्र पक्प्रत्ययोपि न भवति। केवलः गोत्रसंज्ञां निमित्तीकृत्य यः प्रत्ययः ञञ् सः एव भवति इत्यर्थः। एवं खलु। इति एतावान् विशेषः एव अस्मिन् प्रत्युदाहरणे वर्तते। इदानीम् अग्रिमं वार्तिकमनुसरामः। किं कथयति तत् पश्यन्तु। यूनश्च कुत्सायां गोत्रसंज्ञेति वाच्यम् इति। तत्र यूनश्च यूनः इति षष्ठीविभक्तेः एकवचनं भवति। युव संज्ञकः विवक्षितः अत्र युवन् शब्देन। च इति अव्ययपदं भवति। कुत्सायाम् इति कुत्सा इति शब्दस्य तत्र सप्तमी विभक्तेः एकवचनं भवति। कुत्सा नाम तदेव निन्दा। अग्रे गोत्रसंज्ञा, गोत्राख्यासंज्ञा, गोत्रसंज्ञा अथवा गोत्र इति संज्ञा, गोत्रसंज्ञा प्रथमाविभक्तेः एकवचनं भवति। ततः इति अव्ययं भवति। वाच्यमिति प्रथमान्तं वर्तते। एवं किल। उदाहरीयते गार्ग्यो जाल्मः इति। प्रकृते युवसंज्ञा न भवति। एवं किल। यूनश्च कुत्सायां नाम युवसंज्ञकः यः वर्तते अथवा युवसंज्ञकत्वं यः अर्हति तादृशस्यापि युवसंज्ञा न भवति यदि कुत्सा गम्यमाना भवति इति। एवं किल। कुत्सा नाम निन्दा। एवं किल। तर्हि कथं कुत्सा युवसंज्ञकस्यापि भवितुमर्हति तत्र व्याख्याता कथयन् अस्ति। पश्यन्तु। यः वृद्धान् अनादृत्य स्वातन्त्र्यं भजते तद्विषयम् इति कथयति। एवं खलु। पूर्वं पूजा कथं गम्यमाना आसीत्, सः विषयः यदि श्रुतः तर्हि प्रकृते कुत्सा कथं गम्यमाना भवति इत्यपि विषयः सरलतया अवगम्यते। पुनः पश्यन्तु। यः वृद्धान् अनादृत्य नाम वृद्धानां श्रवणं न करोति, वृद्धैः जीवनोपयोगिनः ये उपदेशाः अथवा ये नियमाः कृताः वर्तन्ते तान् न शृणोति, तान् अश्रुत्वा तत्र करणम् अकृत्वा स्वातन्त्र्यं भजते, स्वातन्त्र्येण प्रवर्तते, स्वेच्छाचारी स्वैरी भवति यः, तद्विषयं नाम तादृशविषये गम्यमाने इदम् उच्यमानं वर्तते। अतः तादृशः यः जनः सः कुत्सितः जनः अथवा कुत्सा तत्र गम्यमाना भवति। यदि कश्चन युवा अपि, युवा नाम तदेव गतसूत्रत्रयेण यः उक्तः युवा एषः भवति। जीवति वंशे युवा इत्यतः आरभ्य वान्यस्मिन् सपिण्डे स्थविरतरे जीवति एतावत्पर्यन्तम्। एवं किल। तर्हि तादृशः युवसंज्ञकोऽपि तत्र गोत्रसंज्ञां प्राप्नोति यदि कुत्सा गम्यमाना भवति इति। अत एव गार्ग्यो जाल्मः इति। नाम एषः गर्गकुलोत्पन्नः कश्चन युवसंज्ञकः एव,
अपत्यत्वेन विवक्षितः चतुर्थादि इत्युक्तं खलु। जीवति वंशे युवा, वंशे पित्रादौ जीवति, पौत्रादेः अपत्यं चतुर्थादि, तद् युवसंज्ञं भवति, न तु गोत्रसंज्ञम्। अतः युवसंज्ञकेन येन भाव्यं, तत्र यदि कुत्सा गम्यमाना वर्तते तर्हि तस्य युवसंज्ञायाः अपायः भवति, गोत्रसंज्ञा एव तत्र सम्पद्यते। अतः गर्गशब्दात् गोत्रसंज्ञकः प्रत्ययः एव तत्र भवति यङ्, गर्गादिभ्यो यङ्। तत्र कुत्सा गम्यमाना वर्तते इति कृत्वा इति उदाहरणम्। जाल्मः नाम तदेव दुष्टः अथवा नीचः, कुत्सितो वा। गार्ग्यः इत्यस्य तदेव विशेषणत्वेन प्रयुक्तं जाल्मः। किन्निमित्तं? कुत्सां स्फोरयितुम्। अग्रे कथयति, कुत्सा इति किं? गार्ग्यायणः। कुत्सायां गम्यमानायामेव एषा व्यवस्था। यदि तु कुत्सार्थः अथवा निन्दार्थः गम्यमानः नास्ति तर्हि तु युवसंज्ञां निमित्तीकृत्य यः प्रत्ययः भवति सः प्रत्ययः भवत्येव। अतः गर्गशब्दादादौ तदेव यत् यञ् प्रत्ययः गोत्रापत्यार्थे, ततः अग्रे फक् प्रत्ययः भवति। अतः गार्ग्यायणः इति रूपं सिद्ध्यति। अस्य च रूपस्य सिद्धिः अस्माभिः पूर्वं कृता एव इति एतावान् विशेषः एतद्वार्तिकगतः वर्तते। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमे सूत्रे तत्र विशिष्टाः केचन सिद्धान्ताः अस्माभिः चर्चनीयाः वर्तन्ते। सूत्रं भवति एको गोत्रे इति। तत्र पदच्छेदं पश्यामः, यदि पदपरिचयं पश्यामः तर्हि एकः इति संख्यावाचकस्य शब्दस्य प्रथमाविभक्तेः एकवचनं भवति। ततः गोत्रे, गोत्र इत्यस्य शब्दस्य सप्तमीविभक्तेः एकवचनं भवति। तत्र च किन्नाम गोत्रम् इति अस्माभिः विस्तरेण पूर्वं पठितमेव। तत्र ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषां सर्वेषाम् अनुवर्तनं भवति। इदं नियमसूत्रं भवति। कः नियमः एतेन क्रियते तद् अचिरेण एव सूत्रार्थं ज्ञात्वा वयं स्पष्टीकरिष्यामः। व्याख्यातारम् अनुसरामः। किं कथयति? संख्याविशेषोपादाने नाम संख्याविशेषस्य उपादाने, उपादाने नाम ग्रहणे, क्व कृतम् उपादानं कस्य? संख्याविशेषस्य इति चेत् सूत्रे कृतं। सूत्रं किं वर्तते? एकः गोत्रे इति वर्तते। तत्र एकः इति संख्यावाचकः शब्दः वर्तते खलु। अतः तस्य उपादाने, उपादाने नाम तस्य ग्रहणे इति। अग्रे कथयति, तदितरसंख्याव्यवच्छेदस्य स्वभावसिद्धत्वात् एकः एव इति गम्यते। यदा सूत्रार्थम् एकवारं पठित्वा आगच्छामः चेत् तत्र किमुक्तं? गोत्रे एकः एव प्रत्ययः स्यात्, एवं खलु।
उपगोः गोत्रापत्यम् औपगवः गार्ग्यः नाडायनः इत्यादीनि उदाहरणानि तु अग्रे साधयिष्यन्ते। परन्तु सूत्रार्थकरणसमये तत्र एकः एव इति अर्थः कुतः आगतः इत्यस्य विषयः। एकः एव प्रत्ययः एवकारः कुतः तं विषयं स्पष्टीकुर्वन् कथयन्नस्ति व्याख्याता। नाम सङ्ख्याविशेषोपादाने सङ्ख्याविशेषस्य ग्रहणं यत् सूत्रे कृतं तदितरसङ्ख्याव्यवच्छेदस्य स्वभावसिद्धत्वात्। नाम काचित् सङ्ख्या यदि गृहीता भवति अथवा पठिता भवति अथवा कस्याश्चित् सङ्ख्यायाः उपादानं नाम ग्रहणं कृतं भवति क्वचित्, तर्हि सा सङ्ख्या स्वकीयस्य अस्तित्वस्य कारणात् इतरसङ्ख्याव्यवच्छेदिका भवति। नाम इतरसङ्ख्यायाः व्यावर्तनं करोति इत्यर्थः। स्वकीयायाः एव च अस्तित्वं तत्र उपस्थापयति अथवा स्वस्य एव अस्तित्वं तत्र उपस्थापयति। इदं स्वभावसिद्धं वर्तते। सङ्ख्यागतः कश्चन विशिष्टः स्वभावः एषः वर्तते। तदेव अग्रे कथयति स्वभावसिद्धत्वात् एकः एव इति गम्यते। नाम एकः एव इति अर्थः लभ्यते इत्यर्थः। अतः सूत्रार्थकरणसमये तथा उक्तम् इति अभिप्रायः। अग्रे कथयति अपत्याधिकारात् प्रत्ययाधिकाराच्च अपत्यप्रत्ययः इति तद्विशेष्यलाभः इति। तद्विशेष्य नाम तस्य विशेष्यलाभः तद्विशेष्यलाभः तस्य कस्य एकः इति यत् प्रयुक्तं सूत्रे तस्य एकः इति पदस्य विशेष्यम् एवं रीत्या लभ्यते। कथं लभ्यते नाम अपत्याधिकारः वर्तते एषः एवं किल। पुनश्च प्रत्ययाधिकारोऽपि वर्तते। प्रत्ययः परश्च इत्यतः प्रत्ययः इत्यपि आयाति। अतः अपत्यप्रत्ययः नाम एकः एव अपत्यप्रत्ययः इत्यर्थः। नाम एकः इत्यस्य विशेष्यम् इदं लभ्यते। किम् अपत्यप्रत्ययः एकः इति तु विशेषणम् अस्त्येव। नाम एकः एव अपत्यप्रत्ययः इत्यर्थः एवं किल। तदाह नाम एतावत् आशयं मनसि निधाय सूत्रार्थं कथयति। किं कथयति तत् पश्यन्तु। गोत्रे एकः एव प्रत्ययः स्यात् इति एवं खलु। नाम गोत्रे गोत्रञ्च नाम किं भवति इति अस्माभिः दृष्टम्। अपत्यं पौत्रप्रभृतिगोत्रं तादृशे गोत्रे विवक्षिते खलु एकः एव प्रत्ययः भवति इति। एकः एव अपत्यप्रत्ययः भवति इत्यपि तत्र अवधानं कर्तव्यम् एवं खलु। तर्हि तत्र उदाह्रियते औपगवः इति। तत्र उपगोः गोत्रापत्यम् इति विग्रहः खलु क्रियते। पश्यन्तु व्याख्यात्रा उच्यमानं वर्तते उपगोः गोत्रापत्ये तस्यापत्यम् इति अण् वा न वा। गोत्रापत्यार्थे अत्र अण् प्रत्ययः विहितः। अतः उपगु अण् आदिवृद्धिः यथा अस्माभिः उपगोः अपत्यम् औपगवः इति साध्यते तद् उपगोः गोत्रापत्यम् इत्यस्मिन् अर्थे तत्र अण् प्रत्ययः भवति। नाम तर्हि अस्य सूत्रस्य किं प्रयोजनं प्रकृते कस्य एको गोत्रे इत्यस्य। अस्य प्रयोजनमिदं नाम उपगोः अपत्यार्थे आदौ प्रत्ययः कर्तव्यः
तदनन्तरं तत्र पुनः गोत्रापत्यार्थे स एव प्रत्ययः कर्तव्यः इति नास्ति। तत्र एकः एव प्रत्ययः विधेयः। अवगम्यते किल? नाम उपगोः अपत्यम् आदौ अस्मिन् अर्थे अणं कुर्मः, औपगव इति साधयामः। पुनः औपगव इति अकारान्तात् शब्दात् गोत्रापत्यार्थे प्रत्ययान्तरं कुर्मः। सः अण् वा इञ वा इति नास्ति। एवं रीत्या प्रत्ययमाला नापेक्षिता, बहवः प्रत्ययाः नापेक्षिताः। गोत्रे विवक्षिते एकः एव प्रत्ययः कर्तव्यः। नाम एकस्याः एव प्रकृतेः एकस्मिन्नेव प्रत्यये कृते तत्र गोत्रार्थः अथवा गोत्रार्थे यद्रूपम् अपेक्षितं तद् रूपम् अस्माकं सविधे लभ्यते इति। यद्यपि बहवः प्रत्ययाः प्राप्ताः, अतः एव नियमाय इदम् उच्यते। अत्र बहु किमपि वक्ष्यते अग्रे व्याख्यात्रा, इतोपि विस्तरेण अस्माभिः अयं विषयः चर्चनीयः अस्ति अग्रे। एवं खलु? नाम आदौ उपगोः अपत्यार्थे प्रत्ययः भवतु, पुनः उपगोः अपत्यार्थे प्रत्ययविधानानन्तरं यद्रूपं लभ्यते तादृशान्तात् पुनः तत्र गोत्रापत्यार्थः प्रत्ययः भवतु इति वस्तुतः तत्र प्रक्रियापूर्वकम् एवं रीत्या प्रत्ययानां प्राप्तिः सञ्जाता। परन्तु तथा तु प्रकृते न भवति। गोत्रे विवक्षिते एकः एव प्रत्ययः भवतु इति एतेन सूत्रेण नियमः क्रियते, एको गोत्रे इत्यनेन। समीचीनम्। अतएव मूले उक्तम् उपगोर्गोत्रापत्यम् औपगवः इति। अग्रिमम् उदाहरणं पश्यन्तु। गार्ग्यः इति व्याख्याता कथयति, गर्गस्य गोत्रापत्ये गर्गादिभ्यो इति ञञ्, गोत्रापत्यार्थे गर्गादिभ्यो ञञ् इत्यनेन ञञ् प्रत्ययः भवति। आदिवृद्धिः भत्वात् अलोपः गार्ग्य मेलनेन गार्ग्य सुसस्यरुत्वविसर्गे सति गार्ग्यः इति रूपं सिद्ध्यति इत्यर्थः। समीचीनम्। तृतीयं रूपं दत्तं नाडायनः इति। तत्र नडस्य गोत्रापत्ये कथयति अग्रे, नडादिभ्यः इति फक् सूत्रमेव वर्तते। नडादिभ्यः फक् अग्रे आगमिष्यति, अग्रे पठिष्यामः। नडादिगणपठितेभ्यः शब्देभ्यः, नाम केचन विशिष्टाः शब्दाः नडादिगणे पठिताः, तेभ्यः शब्देभ्यः फक् इति प्रत्ययः भवति। अतः गोत्रापत्यार्थे प्रकृते फक् प्रत्ययः भवति इति कृत्वा नड् फक् फकारस्य स्थाने आयनादेशः, नड् आयन आदिवृद्धिः किति च इत्यनेन नाडायन सुसस्यरुत्वविसर्गे सति नाडायनः इति रूपं भवति इत्यर्थः। एवं किल? तर्हि पश्यन्तु, उपगोः अपत्यम् औपगवः एव भवति, तस्य औपगवस्यापि अपत्यम् औपगवः एव भवति, तस्य औपगवस्यापि अपत्यम् औपगवः एव भवति। एवम् अग्रे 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 येपि तत्र गोत्रत्वेन विवक्षिताः, अपत्यं पौत्रप्रभृतिगोत्रम् इति। पौत्रादयः पौत्रप्रभृतयः गोत्रसंज्ञकेन विवक्षिताः, ते सर्वेपि औपगवपदवाच्याः एव। एवं गर्गस्य गोत्रापत्यानि गार्ग्यपदवाच्याः एव। एवं नडस्य गोत्रापत्यानि नाडायनपदवाच्याः एव। तत्र अतिरिक्तस्य प्रत्ययस्य अपेक्षा नास्ति, एकः एव प्रत्ययः भवति इत्यर्थः। समीचीनम्। इति कश्चन विशेषः एको गोत्रे इत्यस्मिन् सूत्रे अस्माभिः दृष्टः। एतावता तु सूत्रार्थः अपि च उदाहरणानि साधितानि। अस्य सूत्रस्य प्रयोजनम् अग्रे कारिकाद्वयेन वक्ष्यते। गोत्रे स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा इत्यादि कारिकाः भवन्तः पश्यन्तः सन्ति खलु। कारिकाद्वयम् अग्रे वर्तते। तेन
कारिकाद्वयेन अस्य सूत्रस्य प्रयोजनं, यद्यपि नियमसूत्रमिदं वर्तते इत्युक्तमेव, परन्तु तत्र विस्तरेण अग्रे कथयिष्यते। तमेव विषयम् इतोपि विस्तरेण सरलतया च अस्माकं कृते व्याख्याता अपि कथयन् अस्ति, अतः तमपि शृणुमः। किं कथयति पश्यन्तु। गोत्रे एकः एव प्रत्ययः स्याद् इत्युक्तौ तु, नाम एवं रीत्यादि सूत्रार्थः क्रियेत। तर्हि तु कथं यदि सूत्रार्थः क्रियेत तत्र किञ्चित् स्पष्टता अस्माभिः बुद्धौ स्थापनीया। किं कथयन् अस्ति व्याख्याता? गोत्रे एकः एव प्रत्ययः स्यात्, परन्तु सूत्रार्थः कथं वर्तते? गोत्रे एकः एव अपत्यप्रत्ययः स्यात् इति भेदः अस्ति। नाम व्याख्याता किं वक्तुम् इच्छति चेत्, अपत्यग्रहणं यदि न क्रियेत, गोत्रे एकः एव अपत्यप्रत्ययः स्यात् इति खलु सूत्रार्थकरणसमये उक्तं। तथा यदि नोच्येत, परन्तु किमुच्येत? गोत्रे एकः एव प्रत्ययः स्यात्, एकः एव प्रत्ययः स्यात् इत्येव उच्येत। एकः एव अपत्यप्रत्ययः न स्यात् इति न उच्येत। इति न उच्येत यदि एकः एव अपत्यप्रत्ययः स्यात् इति न उच्येत यदि, तर्हि किं स्यात् तद् कथयति। इत्येव उक्तौ तु, नाम एकः एव प्रत्ययः स्यात् इति इत्येव उक्तौ तु कथयति। अनन्तरापत्यप्रत्ययान्तात् औपगवशब्दात् इञ प्रत्ययो न निवार्येत इति। अनन्तरापत्ययान्त औपगवशब्दात्। इदानीमत्र अनन्तरापत्ययः कः भवति? अनन्तरापत्यं किं भवति, उत्तरापत्यं च किं भवति इत्येतस्मिन् विषये स्पष्टता किञ्चित् कर्तव्या। उपगुः अस्ति, मूलपुरुषः, तस्य अपत्यं नाम तस्य पुत्रः अग्रे यः, सः अनन्तरापत्यमित्युच्यते। तस्य पुत्रस्यापि पुत्रः अर्थात् पौत्रः, कस्य? उपगोः पौत्रः, सः उत्तरापत्यं भवति। एवं किल? अतः कथयन् अस्ति, नाम प्रकृते गोत्रे एकः एव प्रत्ययः इति सूत्रार्थः यदि क्रियेत, तर्हि अनन्तरापत्यप्रत्ययान्तात् औपगवशब्दात्, यथा उपगोः अपत्यम् औपगवः, सामान्येन अपत्यार्थे नाम अनन्तरापत्यार्थे अपि तत्र अणप्रत्ययः एव कर्तव्यः खलु, केन? तस्य अपत्यम् इत्यनेन। अतः औपगवशब्दात्, पुनः औपगव इत्यस्मात् शब्दात् गोत्रापत्यार्थे अकारान्तत्वात् इञ प्रत्ययः स्यात्। यदि एकः एव प्रत्ययः इत्येव उच्येत, एकः एव अपत्यप्रत्ययः इति नोच्येत खलु। एकः एव अपत्यप्रत्ययः नाम गोत्रे एकः एव गोत्रापत्यप्रत्ययः इत्यर्थः तत्र, एवं खलु। अतः तर्हि इञ प्रत्ययस्य निवृत्तिः न स्यात्। उपगोः अपत्यम् अर्थात् अनन्तरापत्यम् इत्यस्मिन् अर्थे अण औपगव इति अकारान्तशब्दः सिद्धः भवति। अकारान्तेभ्यः तु तत्र इञ प्रत्ययः विहितः अपत्यार्थे, कीदृशेपि अपत्यार्थे, गोत्रापत्यार्थो वा अथवा तत्र अनन्तरापत्यार्थो वा कीदृशोपि विशेषविधानाभावात् अकारान्तः अस्ति चेत् तस्मात् इञ स्यात्, केन? अत इञ इत्यनेन स्यात्, एवं खलु। कुतः कथयति?
नियमस्य सजातिविषयतया अयं नियमः खलु कः एको गोत्रे सजातिविषयतया गोत्रप्रत्ययान्तादेव गोत्रप्रत्ययो वार्येत इति एवं खलु नाम गोत्रप्रत्ययान्तादेव गोत्रसंज्ञकस्य प्रत्ययस्य निवारणं स्यात् एवं खलु परन्तु अनन्तरापत्यार्थः यः वर्तते अथवा अनन्तराप्रत्ययान्तः यः वर्तते औपगव इत्यादिशब्दः यः गोत्रसंज्ञकः नास्ति गोत्रप्रत्ययान्तः नास्ति अपि तु अनन्तरापत्यान्तः वर्तते अनन्तरापत्यान्तः वर्तते एवं खलु तर्हि गोत्रप्रत्ययान्तादेव गोत्रप्रत्ययस्य निवारणं स्यात् एवं खलु अनन्तरापत्यप्रत्ययान्तात् तु तत्र गोत्रप्रत्ययस्य निवृत्तिः न स्यात् अपेक्षिता तु तत्रापि औपगव इति शब्दः यः साधितः अनन्तराप्रत्ययविधानद्वारा ततः पुनः अस्माकं कृते गोत्रप्रत्ययस्य अपेक्षा नास्ति एवं खलु कथयति अतः अपत्यग्रहणम् इत्याहुः अतः एव तत्र एको गोत्र इति सूत्रकरणसमये अपत्यग्रहणं क्रियते इति गतसूत्रात् अपत्यम् इत्यस्य अनुवर्तनं प्रकृते स्वीक्रियते अतः तत्र सूत्रार्थः क्रियते कः सूत्रार्थः इति चेत् गोत्रे एकः एव अपत्यप्रत्ययः स्यात् इति न तु बहवः प्रत्ययाः स्युः एवं खलु यतः औपगव इत्यस्मात् यदि इञ्प्रत्ययः स्यात् तर्हि तु औपगविः इति उपगोः गोत्रापत्यम् औपगविः इति अनिष्टः प्रयोगः स्यात् यद्यपि उपगोः गोत्रापत्यं वा भवतु अनन्तरापत्यं वा भवतु सः औपगवः इत्येव तत्र व्यवहर्तव्यः नाम स एव प्रयोगः तत्र अपेक्षितः इत्यर्थः एवं किल एतदर्थं तत्र अपत्यग्रहणं कृतम् इति आहुः इति कथयन्ति के विद्वांसः इत्यर्थः अग्रे गच्छामः किं कथयति ननु एकस्मिन् गोत्रे युगपत् अनेकप्रत्यय अप्रसक्तेः व्यर्थम् इदं सूत्रम् इति चेत् इति पूर्वपक्षिणा उच्यते नाम एकस्मिन् गोत्रे विवक्षिते सति युगपत् अनेकप्रत्यय अप्रसक्तेः युगपत् तत्र अनेकप्रत्ययानां तु प्राप्तिरेव न भवति अनेकस्य प्रत्ययस्य प्राप्तिरेव न भवति न वा यदा एकं गोत्रसंज्ञकं यदा विवक्षितं भवति तदा अतः का वा अपेक्षा एको गोत्रे इत्यस्य सूत्रस्य इति चेत् यदि उच्यते भवता एवं रीत्या यदि शङ्क्यते केन पूर्वपक्षिणा तर्हि तथा न शङ्कनीयं तदेव उच्यते मैवम् एवं न कथयति अपत्यशब्दो हि पुत्रे एव रूढः इति एकः पक्षः अपत्यशब्दः यः वर्तते सः पुत्रार्थे एव रूढः वर्तते इति कश्चन एकः पक्षः वर्तते पुत्रात् साधारणः इत्यन्यः पक्षः इति प्रकृतसूत्रभाष्ये स्थितम् खलु नाम कोशादीन् यदि पश्यामः यथा पूर्वमपि अस्माभिः पठितमासीत् अस्मिन्नेव प्रकरणे वा न वा कोशं पश्यामः यदि तर्हि तु तत्र अपत्यशब्दः पुत्रे एव रूढः नाम पुत्रार्थे एव रूढः वर्तते पुत्राय एव अपत्यशब्दप्रयोगो भवति न केवलः पुत्रः एव परन्तु पौत्रादयः अन्येपि सर्वेपि तत्र अपत्यशब्देन गृह्यन्ते इति भाष्ये उक्तं खलु तदेव समारयन्नस्ति पुत्रात् साधारणः इत्यन्यः पक्षः इति
सूत्रभाष्ये स्थितम् इति पक्षद्वयं वर्तते। अग्रे कथयति तदेतत् अपत्यं पौत्रप्रभृति अर्थात् अपत्यं पौत्रप्रभृति गोत्रम् इति सूत्रव्याख्यावसरे प्रपञ्चितं च अस्माभिः नाम व्याख्याता स्वस्मै आत्मानं कथयन् अस्ति। नाम तत्र अस्माभिः अयं विषयः विस्तरेण प्रपञ्चितः अस्माभिः पठितश्च स्मरामश्च वयम् अपत्यं पौत्रप्रभृतिगोत्रम् इत्यत्र कथयति। तत्र प्रथमपक्षे नाम इदानीं व्याख्यात्रा यः आक्षेपः कृतः कः नाम इदं सूत्रमेव मास्तु भोः इति। तत्र तेन युक्तिः प्रदर्शिता खलु, नन्वेकस्मिन् गोत्रे युगपद् अनेकप्रत्यय अप्रसक्तेः इदं सूत्रमेव व्यर्थम् इति या विप्रतिपत्तिः प्रकटिता तस्याः विप्रतिपत्तेः समाधानम् इदानीं पक्षद्वयं पुरस्कृत्य क्रियमाणं वर्तते। आदौ तु अपत्यपक्षे अपत्यशब्दस्य अर्थविषये यत् पक्षद्वयं वर्तते तत् पक्षद्वयं स्पष्टीकृतं। तस्मिन् पक्षद्वये अस्माभिः इतोपि सूक्ष्मबुद्धिः तत्र काचित् कर्तव्या भवति। तत्पक्षद्वयम् अस्माभिः स्मर्येत इति अहं भावयामि। अतः एव प्रकृते अग्रे व्याख्याता कथं समाधानं करोति, कथं च अस्य सूत्रस्य प्रयोजनं कथयिष्यति, सः विषयः स्पष्टः भविष्यति। अतः आदौ प्रथमं पक्षमादाय चिन्तनम् अत्र क्रियते। तदेव कथयति। तत्र प्रथमपक्षे प्रथमः पक्षः कः पुनः पश्यन्तु उपरि, अपत्यशब्दो हि पुत्रे एव रूढः इति एकः पक्षः, नाम एषः प्रथमः पक्षः। द्वितीयं पक्षं प्रति अपि आगच्छामः यदा द्वितीयस्य पक्षस्य चर्चायाः आरम्भः भविष्यति तदा। कथयति तत्र प्रथमपक्षे उपगोः पौत्रे अपत्यप्रत्ययेन बुबोधयिषिते सति, उपगोः पौत्रार्थे अपत्यप्रत्ययेन बुबोधयिषिते सति, नाम अपत्यप्रत्ययत्वेन यदा अस्माभिः बोधः कारणीयः वर्तते तादृशे बोधे सति, अथवा इतोपि सरलैः वचोभिः यदि कथनीयं तर्हि उपगोः गोत्रापत्यत्वे विवक्षिते सति अथवा गोत्रापत्ये विवक्षिते सति इत्यर्थः। तस्य उपगुपुत्रापत्यस्य, एवं खलु, नाम उपगोः अपत्यं नाम उपगुपुत्रापत्यम् इत्यर्थः। उपगोः यः पुत्रः तस्य अपत्यम् इत्यर्थः, एवं खलु। कथयति तस्य उपगुपुत्रापत्यस्य उपगुं प्रति अपत्यत्वाभावात्, नाम तस्य उपगुं प्रति तु अपत्यत्वमेव नास्ति यदि प्रथमं पक्षं स्वीकुर्मः वा न वा। नाम पुत्रे एव रूढः कः अपत्यशब्दः इति पक्षं यदि स्वीकुर्मः तर्हि उपगोः तु सः अपत्यं नास्ति, कः पौत्रः, तदेव कथयन् अस्ति। उपगुं प्रति अपत्यत्व अभावात्, नाम तस्य अपत्यत्वं नास्ति, कथयति तस्य अपत्यम् इत्यण न सम्भवति इति। नाम तस्य अपत्यम् इत्यनेन अण न सम्भवति, उपगोः पौत्रे विवक्षिते। कुतः? यदा उपगोः अपत्यं नास्ति सः तु उपगोः पुत्रस्य अपत्यं वर्तते, एवं खलु। अतः अण न सम्भवति। अपेक्षितश्च प्रयोगः कः? औपगवः इत्येव। उपगोः अनन्तरापत्यमपि औपगवः। उपगोः गोत्रापत्यम् अर्थात् पौत्रादिः यः वर्तते सोऽपि औपगवः एव। परन्तु प्रथमः पक्षः यदि स्वीक्रियते तर्हि तत्र अणप्रत्ययः न सम्भवति। अपि च बुद्धिः तत्र स्थापनीया। एषः विचारः सर्वोपि कुतः आरब्धः वर्तते? सूत्रवैयर्थ्यम् उच्यमानमासीत् केन? पूर्वपक्षेण।
सूत्रवैयर्थ्यञ्च कथं तेन उक्तं तदपि बुद्धौ स्थापनीयं। प्रकृतिपक्षद्वयम् आदाय अस्माभिः कथं कथं चिन्तनं क्रियमाणं वर्तते इत्येष विषयोऽपि सर्वः बुद्धौ स्थापनीयः। अग्रे कथयति, उक्तवान् किम् अणन सम्भवति, कथयति अग्रे। ततश्च उपगुपुत्रे वाच्ये तस्यापत्यम् इत्यण, नाम उपगोः पुत्रे वक्तव्ये अथवा विवक्षिते तु, नाम अनन्तरापत्यार्थे तु तस्यापत्यम् इति अण, नाम तस्यापत्यम् इत्यनेन अण भवितुम् अर्हत्येव। कथयति, तस्यापत्यम् इति अण औपगवशब्दे व्युत्पादिते सति, नाम आदौ औपगवशब्दः व्युत्पादनीयः, एवं खलु। कथयति, व्युत्पादिते सति औपगवस्य अपत्ये वस्तुतः उपगोस्तृतीये गोत्रे विवक्षिते औपगवशब्दात् अत इञ इति नाम तदेव औपगव इति अकारान्तात् शब्दात् अत इञ इत्यनेन सूत्रेण इञ प्रत्ययः स्यात्। कथयति, औपगविः इत्यनेन एव उपगोस्तृतीयः बोधनीयः स्यात् इति। उपगोः यः तृतीयः वर्तते, कः, पौत्रादिः, तस्य बोधः एवम् औपगवि इति शब्दात् भविष्यति। परन्तु प्रयोगः कः अपेक्षितः, औपगवः इत्येव प्रयोगः वस्तुतः अपेक्षितः। समीचीनम्। अतः प्रथमपक्षः यदि अङ्गीक्रियते अपत्यशब्दस्य अर्थकथनविषये, तर्हि इमाः समस्याः सन्ति। औपगविः इति तु प्रयोगः नापेक्षितः। कुतः? अव्यवहृतत्वात् अथवा अनिष्टत्वात्। एवं किल। अग्रे कथयति, एवञ्च उपगोस्तृतीये विवक्षिते उपगोः अण् औपगवात् इञ इति प्रकृतिद्वयात् प्रत्ययद्वयम् अनिष्टं स्यात्। प्रकृतिद्वयं खलु सम्पद्यते। आदौ मूलप्रकृतिः उपगु इति स्वीकर्तव्या, ततः अनन्तरापत्यार्थे अणिति प्रत्ययः विधातव्यः। समीचीनं। किं सिद्धम्? औपगव इति सिद्धं। पुनः औपगव इति अन्यां प्रकृतिं स्वीकृत्य ततः अन्यः कश्चन प्रत्ययः इञ इति विधातव्यः। एवञ्च आहत्य उपगोः पौत्रादिं वक्तुं प्रकृतिद्वयस्य अत्र अपेक्षा स्यात्, प्रत्ययद्वयस्य च अत्र अपेक्षा स्यात्। मूलप्रकृतेः एकः प्रत्ययः, पुनः अनन्तरापत्यार्थे निष्पन्ना या प्रकृतिः औपगव इति, तस्मात् प्रत्ययान्तरम्। एवं खलु। अतः प्रकृतिद्वयात् प्रत्ययद्वयम् अनिष्टं स्यात्। तच्च अनिष्टं वर्तते। तत् कुतः अनिष्टम् इति चेत् औपगविः इति प्रयोगः एव नापेक्षितः भोः, अतः अनिष्टं तत्। एवं खलु। अग्रे कथयति, तत्र यद्यपि उपगोः अनिष्टः, एवं खलु, नाम उपगुशब्दात् तु अण इष्टः एव, तत्र क्लेशो नास्ति। तथापि उपगोस्तृतीये विवक्षिते अनिष्टम् इञ प्रत्ययम् अणप्रत्ययो जनयति इति सोऽपि अनिष्टः एव इति। उपगोः नाम अनन्तरापत्यार्थे तु अण यः वर्तते सः तु इष्टः एव। तथापि उपगोः यः तृतीयः विवक्षितः वर्तते, नाम तस्य पौत्रादिः अथवा गोत्रसंज्ञकः यः विवक्षितः, कथयति, अनिष्टम् इञ प्रत्ययम् अणप्रत्ययः जनयति। नाम अणप्रत्ययः यः वर्तते सः अणप्रत्ययः अथवा अणप्रत्ययान्तः यः शब्दः वर्तते औपगव इति, सः औपगव इति अणप्रत्ययान्तः तत्र अनिष्टम् इञ प्रत्ययान्तमपि जनयति। कुतः? अकारान्तत्वं तस्य सम्पद्यते।
अकारान्तत्वं सम्पद्यते इति अत इञ इत्यनेन तत्र इञ इति भवति। कथयति सः अपि अनिष्टः एव, नाम सोऽपि नापेक्षितः, सः इञ सर्वथा अनिष्टः एव वर्तते। कथयति तथा च तत्र अनिष्टप्रत्ययद्वयनिवृत्तये, नाम प्रत्ययद्वयं यद् वर्तते तत् सर्वथा अनिष्टं वर्तते गोत्रं वक्तुम् अथवा गोत्रार्थं वक्तुम्। अतः तन्निवृत्तये, तस्य निवृत्त्यर्थम् एको गोत्रे अपत्यप्रत्ययः अथवा एकः अपत्यप्रत्ययः गोत्रे स्यात्, एवं वा अत्र पङ्क्तिः तत् पङ्क्तेः अन्वयं कृत्वा अस्माभिः अर्थः ज्ञातव्यः, एवं खलु। तथा च किमुक्तं तत्र अनिष्टप्रत्ययद्वयनिवृत्तये, नाम प्रत्ययद्वयस्य निवृत्तिः भवतु, यतः सा तत्प्रत्ययद्वयम् अनपेक्षितं नापेक्षितमिति कृत्वा कथयति एको गोत्रे अपत्यप्रत्ययः, नाम गोत्रे एकः एव अपत्यप्रत्ययः स्यात् इति अनपत्येपि उपगोस्तृतीये अपत्यप्रत्ययो विधीयते इति। नाम यः अनपत्यभूतः वर्तते, कः तृतीयः, यः अपत्यरूपः नास्ति, कस्मिन् पक्षे, यस्मिन् पक्षे अपत्यशब्दः पुत्रार्थमेव भजते, न तु पौत्राद्यर्थं भजते इति यः पक्षः तस्मिन् पक्षे इत्यर्थः। समीचीनम्। अतः अनपत्येपि उपगोस्तृतीये अपत्यप्रत्ययः प्रकृते विधीयते इति। कथयति स च वस्तुतः अण एव, सः कः, सः अण एव भवति इत्युच्यते, न तु इञ। कुतः? अदन्तत्वाभावात् इति। नाम अदन्तत्वमेव न लभ्यते, एवं खलु। नाम उपगु इति साक्षात् मूलप्रकृतिः या वर्तते, तस्याः मूलप्रकृतेः एव तत्र साक्षात् अणप्रत्ययः विधीयते गोत्रापत्यार्थे। उपु इति अकारान्तत्वं न भजते इति कृत्वा ततः तत्र इञप्रत्ययः न सम्भवति, अदन्तत्वं नास्ति इति कृत्वा। अग्रे कथयति विहिते च तस्मिन्, कस्मिन् अणि, विहिते च तस्मिन् औपगवात् इञपि निवर्तते, नाम इञः अपि निवृत्तिः भवति। कुतः? उक्तं खलु एको गोत्रे इत्यतः। कथयति गोत्रे बुबोध ईशिते एकस्य एव प्रत्ययस्य विधेः इति। नाम गोत्रत्वेन यदि विवक्षा वर्तते तर्हि एकस्य एव प्रत्ययस्य तत्र विधानं क्रियते, तत्र नियमः क्रियते, केन? एको गोत्रे, स च नियमः अदेव क्रियते भोः। कथयति अतः प्रत्ययद्वयमाला निवर्तते इति। नाम प्रत्ययद्वयरूपिणी या माला तत्र भवति, सा च कथं भवति, सा अधुना अस्माभिः दृष्टा एव। नाम आदौ अनन्तरापत्यार्थे प्रत्ययः भवतु, तदनन्तरम् अनन्तरापत्यप्रत्ययान्तात् पुनः गोत्रप्रत्ययान्तः अथवा गोत्रप्रत्ययः तत्र भवतु इति। एतादृशी व्यवस्था नापेक्षिता। कुतः? अनपेक्षितत्वात्, अनिष्टत्वात् इति। एवं खलु। अतः एतादृशप्रत्ययमाला निवर्तनाय तत्र इदं सूत्रम् आरब्धं वर्तते भोः इति। एवं खलु। तत्र वयं पूर्वपक्षिणा सूत्रं नापेक्षितम् इति यदा क्षिप्तं वर्तते तस्मिन्नेव क्रमे स्मः। तत्रापि अपत्यशब्दस्य यः अर्थद्वयं भवति, यदर्थद्वयं भवति तत्र प्रथमम् अर्थम् आदाय एव समन्वयनं क्रियमाणं वर्तते। स च विचारः इतोपि अग्रे प्रवर्त्स्यति। इतः व्याख्यायाम् उक्तं विचारं यत्र वयम् अद्य पठितवन्तः ततः अग्रे अग्रिमपाठे पठिष्यामः। एते विचाराः ध्यानेन श्रोतव्याः। यदि एते विचाराः अवगताः तर्हि अग्रे यत् कारिकाद्वयम्
उपादीयमानं वर्तते ग्रन्थकारेण मूलकारेण, तस्य अवगमनाय विलम्बः एव न भविष्यति, सारल्येन तद् अवगतं भविष्यति। अद्य तावत् अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अपत्याधिकारप्रकरणस्य अयं 12. पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।